आचार्य वराह मिहिर रचित सर्वप्रथम जातक ग्रंथे बृहज्जातक नामके ग्रंथे तेन कालपुरुषस्य अंगेषु द्वादशराशीणां स्थापनम् एवं विहितम् कालांगानि वरांगमाननमुरो हृत्क्रोड़वासो भृतो वस्त्रव्यञ्जनमूरुजानुयुगले जंघे ततोऽङ्घ्रिद्वयम्। अर्थात वरांगम इत्युक्ते शिरः, तत्र मेषराशेः स्थितिः वर्तते। आननम अर्थात मुखम्, तत्र वृषराशेः स्थितिः वर्तते। उरह अर्थात वक्षः, तत्र मिथुनराशेः स्थितिः वर्णिता। हृत् अर्थात हृदयस्थानम्, तत्र कर्कटराशेः स्थितिः वराहमिहिराचार्येण विहिता। क्रोडम अर्थात उदरम्, उदरस्थाने सिंहराशेः स्थितिः वर्णिता। वाशोभृत् अर्थात कटिस्थानम्, तत्र कन्याराशेः स्थितिः प्रदर्शिता। वस्तिः नाभिव्यञ्जनयोरन्तरमध्ये स्थानं वर्तते, तस्य इदानीं हिन्दीभाषायां कोख इति संज्ञा अपि भवति। तत्र तुलाराशेः स्थितिः वर्णिता। व्यञ्जनम् अर्थात् लिङ्गं, गुप् स्थानं वा। तत्र वृश्चिक राशेः स्थितिः वर्णिता। ऊरुयुगलम् अर्थात् जङ्घास्थानम् अपि वक्तुं शक्यते। तत्र धनुराशेः स्थितिः वर्णिता, यथा चित्रे प्रदर्शितं वर्तते। अनन्तरं जानुयुगलम् अर्थात् घुटना हिन्दीभाषायाम् उच्यते। तत्र मकरराशेः स्थितिः वर्णिता। अनन्तरं जङ्घे द्वे, जङ्घास्थानेषु कुम्भराशिः। परन्तु वस्तुतस्तु पिण्डली यत्र वर्तते तत्रैव कुम्भराशेः स्थितिः मन्यते। अङ्घ्रिद्वयम् इत्युक्ते पादयुगलं, चरणयोः मीनराशेः स्थितिः वर्णिता वराहमिहिराचार्येण। एवं प्रकारेण ज्योतिषशास्त्रे विविधविषयाणां चित्रमाध्यमेन अथवा एतादृशः एनिमेशन् माध्यमेन वा विषयाणां प्रतिपादनं क्रियते चेत् बहु आनन्दः आनन्देन छात्राः पठिष्यन्ति। धन्यवादः। प्रवेशव्यासः, राष्ट्रियसंस्कृतसंस्थान जयपुरपरिसरे, ज्योतिषशास्त्रस्य सहायकाचार्यः। धन्यवादः।